युक्ताय शिष्यवात्सल्यमूर्तये चन्द्रशेखराचार्यं सद्गुरुं प्रणमाम्यहम्। गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। महाकाय कोटिसमप्रभा निर्विघ्नं कुर्मे देवा सर्वकार्येषु सर्वदा। सम्प्रतो आगतः प्रतिपत्तये जगत्पितरौ वन्दे पार्वती परमेश्वरौ। श्रीरं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव श्रीमते देवीं स्मरामि। भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवागं स्तनोभिः विजयमदेवहितं विदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो हरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्ददातु। वर्धमान इत्यपि निगमो भवति शतमिति शतं दीर्घमायुः वर्धयन्ति शतमेनमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः शतमानं भवति शतायुः पुरुषस्येन्द्रियायुष्येवेन्द्रिये प्रतिष्ठति। पार्वती भ्रमराम्बा समेत मल्लिकार्जुन महास्वामी संपूर्ण अनुग्रह फल सिद्धिरस्तु। अनुग्रह प्राप्तिरस्तु। आरोग्य ऐश्वर्याभिवृद्धिरस्तु। इच्छा फल सिद्धिरस्तु। कनक वस्तु वाहनाभिवृद्धिरस्तु। आरोग्ये राजद्वारे राजयोगे राजकीये सर्वदा दिग्विजयी फल सिद्धिरस्तु। इष्टकाम्यार्थ फलसिद्धिरस्तु। शतमानं भवति शतायुः पुरुषस्येन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति। समस्ता सुखिनो भवन्तु समस्त सन्मङ्गलानि भवन्तु। जय बोलो अमरनाथ महास्वामी की जय।